श्रीगङ्गाकवचं नारद उवाच ब्रह्मणकेन विधानेन सर्वपापक्षयो भवेत् कथं रक्षेत् सुरश्रेष्ठ साधकानां सुरापगा। ब्रह्मो उवाच साधु साधु त्वया पुत्र साधु कर्म प्रकाशितं कवचं जह्नु कन्याह्या त्रिषु लोकेषु दुर्लभम् अप्रकाश्यं च यद्गोप्य मतस्तत्त्ववदार्यताम्। विनियोगः ओम अस्य श्री गंगा कवच मंत्रस्य नारायण ऋषिर अनुष्टुप छंदः सर्वतीर्थोत्तमा गंगा देवता गंग बीजम गाह शक्ति अव्यक्तम कीलकम श्री गंगा प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यान शुभ्रां भोज शशि प्रभां शशिमुखीं स्वक्षाम्बुजाक्षीं परा मुक्ताहार लसत्कुचां मणिमये राभूषितां भूषणे कंचस्वर्णघटीवराभयकरां श्वेतांबराडंबरां पद्मोत्पीठगतां सुधासमुदितां श्रीदेवभूषां भजे। वंदे देवतरंगिणीं प्रतिदिनं ब्रह्माण्डमाखण्डिनीं शम्भोर्मस्तकमण्डिनीं मुररिपो रंघ्यम्बुजा सेविनीं कल्याणोत्सवकारिणीं कलिमलोन्मूलत्वनिर्मूलिनी मोक्षद्वारकपाटपाटनकरीं नित्यं चिदानन्दिनी। शिरो मे पातु सा गंगा दिव्याच्युतांघ्रुच्युता भालं भागीरथी पातु नेत्रे च जह्नुनन्दिनी श्रुति मे जाह्नवी पातु घ्राणयुग्मं सुरापगा रसनां पातु मे नित्यं गंगा पापप्रणाशिनी वदनं सकलं पातु सदा मंदाकिनी मम स्कंधौ पातु च मे बाहु गंगा सागरगामिनी करौ रक्षतु सा गंगा शंभुमस्तकमण्डिनी हृदयं नाभिमध्यं च पातु देवनदी मम कटिद्वयं सदा पातु ब्रह्माण्डखण्डिनी मम जानुनी जह्नुजा पातु पायादोरुं त्रिमार्गगा गुल्फयुग्मं सदा पातु सा मे शर्मप्रदायिनी प्रपदं पातु मे नित्यं कलिकलमशनाशिनी काशीतलगताया च कालिन्दी संगमाचया सा पातु मम सर्वांगं गंगा गगनमेखला निर्जरैर्वन्दिताया च चतुर्वर्गफलप्रदा तस्या इदं च गंगायाः कवचं परमाद्भुतम् अनन्तव्याधिविध्वंसी कीर्तिबुद्धिप्रवर्धनं शोकदुःखप्रशमनं सर्वरक्षाकरं नृणां शत्रुर्विनाशनं शश्वत सुखसम्पत्प्रवर्धनं योधीयात् कवचं चेतन् मुक्तपापो भवेच्च सः एककालं द्विकालं च त्रिकालं च पठेत्तु यः पठेद्यो वैशतावृत्त्या मासमेकं निरन्तरं धृत्वेदं कवचं कण्ठे गच्छेद्यो यत्र कुत्रचित् स्वप्ने मूर्तिमयीं गंगां वरदां सोऽपि पश्यति धनधान्यसमायुक्तः पुत्रपौत्रसमन्वितः त्रिषु लोकेषु पूज्यः स्यादस्य पाठान्न संशयः शृणुयात् परया भक्त्या वाच्यमानं नरोत्तमः सोऽप्यघोगविनिर्मुक्तो जीवन्मुक्तो भवेच्चयः। दुर्भिक्षे दुर्गबन्धे विषमजलचये कारणे दुष्टचौरे दीप्ते वहनि प्रदाहे प्रबलवरिपुभये राज्यदुःखे प्रवृत्ते स्मृत्वा देवीं च गंगां त्रिभुवनजननीं वा पठेद्यो हि चेतत् तैस्तैर्दुःखैर्विमुक्तो सपदि समनुजो जायते सत्यमेतत्। कुलीनाय च दातव्यं गंगा भक्तिपराय च विष्णुभक्ताय शान्ताय
श्रद्धानाय सर्वदा कुशिष्याय न दातव्यं दुष्टाय च विशेषतः दत्त्वा भक्ताय पुत्राय नेदं फलप्रदं भवेत् साधकाय च शान्ताय गुरोराज्ञानुवर्तिने दातव्यं च त्वया तात दत्त्वानन्तफलं भवेत्। श्री ब्रह्मांड पुराणे ब्रह्मनारद संवादे श्री गंगा कवचम श्री गंगादेव्यार्पणमस्तु। नारद उवाच ब्रह्मन् केन विधानेन सर्वपापक्षयो भवेत् कथं रक्षेत् सुरश्रेष्ठ साधकानां सुरापगा। ब्रह्मो उवाच साधु साधु त्वया पुत्र साधु कर्म प्रकाशितं कवचं जह्नु कन्याह्या त्रिषु लोकेषु दुर्लभम् अप्रकाश्यं च यद्गोप्य मतस्तत्त्ववदार्यताम्। विनियोगः ओम अस्य श्री गंगा कवच मंत्रस्य नारायण ऋषिर अनुष्टुप छंदः सर्वतीर्थोत्तमा गंगा देवता गंग बीजम गाह शक्ति अव्यक्तम कीलकम श्री गंगा प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यान शुभ्रां भोज शशि प्रभां शशिमुखीं स्वक्ष्याम्बुजाक्षीं परा मुक्ताहार लसत कुचां मणिमये राभूषितां भूषणे कंच स्वर्ण घटीवराभयकरां श्वेतांबरां डंबरां पद्मोत्पीठगतां सुधा समुदितां श्रीदेवभूषां भजे। वंदे देवतरंगिणीं प्रतिदिनं ब्रह्माण्डमाखण्डिनीं शम्भोर्मस्तकमण्डिनीं मुररिपो रंघ्यम्बुजा सेविनीं कल्याणोत्सवकारिणीं कलिमलोन्मूलत्वनिर्मूलिनी मोक्षद्वारकपाटपाटनकरीं नित्यं चिदानन्दिनी। शिरो मे पातु सा गंगा दिव्याच्युतांघ्रुच्युता भालं भागीरथी पातु नेत्रे च जह्नुनन्दिनी श्रुति मे जाह्नवी पातु घ्राणयुग्मं सुरापगा रसनां पातु मे नित्यं गंगा पापप्रणाशिनी वदनं सकलं पातु सदा मंदाकिनी मम स्कंधौ पातु च मे बाहु गंगा सागरगामिनी करौ रक्षतु सा गंगा शंभुमस्तकमण्डिनी हृदयं नाभिमध्यं च पातु देवनदी मम कटिद्वयं सदा पातु ब्रह्माण्डखण्डिनी मम जानुनी जह्नुजा पातु पायादोरुं त्रिमार्गगा गुल्फयुग्मं सदा पातु सा मे शर्मप्रदायिनी प्रपदं पातु मे नित्यं कलिकलमशनाशिनी काशीतलगताया च कालिन्दी संगमा च या सा पातु मम सर्वांगं गंगा गगनमेखला निर्जरैर्वन्दिताया च चतुर्वर्गफलप्रदा तस्या इदं च गंगायाः कवचं परमाद्भुतम् अनन्तव्याधिविध्वंसी कीर्तिबुद्धिप्रवर्धनं शोकदुःखप्रशमनं सर्वरक्षाकरं नृणां शत्रुर्विनाशनं शश्वत सुखसम्पत्प्रवर्धनं योधीयात् कवचं चेतन् मुक्तपापो भवेच्च सः एककालं द्विकालं च त्रिकालं च पठेत्तु यः पठेद्यो वैशतावृत्त्या मासमेकं निरन्तरं धृत्वेदमकवचं कण्ठे गच्छेद्यो यत्र कुत्रचित् स्वप्ने मूर्तिमयीं गंगां वरदां सोऽपि पश्यति धनधान्यसमायुक्तः पुत्रपौत्रसमन्वितः त्रिषु लोकेषु पूज्यः शादस्य पाठान्न संशयः शृणुयात् परया भक्त्या वाच्यमानं नरोत्तमः सोऽप्यघोगविनिर्मुक्तो
जीवन्मुक्तो भवेच्चयः दुर्भिक्षे दुर्गबन्धे विषमजलचये कानने दुष्टचौरे दीप्ते वहनि प्रदाहे प्रबलवरिपुभये राज्यदुःखे प्रवृत्ते स्मृत्वा देवीं च गंगां त्रिभुवनजननीं वा पठेद्यो हि चेतत् तैस्तैर्दुःखैर्विमुक्तो सपदि समनुजो जायते सत्यमेतत् कुलीनाय च दातव्यं गंगाभक्तिपराय च विष्णुभक्ताय शान्ताय श्रद्धानाय सर्वदा कुशिष्याय न दातव्यं दुष्टाय च विशेषतः दत्त्वा भक्ताय पुत्राय नेदं फलप्रदं भवेत् साधकाय च शान्ताय गुरोराज्ञानुवर्तिने दातव्यं च त्वया तात दत्त्वानन्तफलं भवेत्। श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीगङ्गाकवचं श्रीगङ्गादेव्यार्पणमस्तु। नारद उवाच ब्रह्मन् केन विधानेन सर्वपापक्षयो भवेत् कथं रक्षेत् सुरश्रेष्ठ साधकानां सुरापगा। ब्रह्मो उवाच साधु साधु त्वया पुत्र साधु कर्म प्रकाशितं कवचं जह्नुकन्याह्या त्रिषु लोकेषु दुर्लभम् अप्रकाश्यं च यद्गोप्य मतस्तत्त्ववदार्यताम्। विनियोगः ओम अस्य श्री गंगा कवच मंत्रस्य नारायण ऋषिर अनुष्टुप् छन्दः सर्वतीर्थोत्तमा गंगा देवता गंग बीजं गाह शक्तिः अव्यक्तं कीलकं श्री गंगा प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शुभ्रां भोज शशिप्रभां शशिमुखीं स्वक्ष्याम्बुजाक्षीं परा मुक्ताहारलसत्कुचां मणिमये राभूषितां भूषणे कञ्चस्वर्णघटीवराभयकरां श्वेताम्बराडम्बरां पद्मोत्पीठगतां सुधासमुदितां श्रीदेवभूषां भजे। वन्दे देवतरङ्गिणीं प्रतिदिनं ब्रह्माण्डमाखण्डिनीं शम्भोर्मस्तकमण्डिनीं मुररिपो रङ्घ्यम्बुजासेविनीं कल्याणोत्सवकारिणीं कलिमलोन्मूलत्वनिर्मूलिनी मोक्षद्वारकपाटपाटनकरीं नित्यं चिदानन्दिनी। शिरो मे पातु सा गंगा दिव्याच्युताङ्घ्रुच्युता भालं भागीरथी पातु नेत्रे च जह्नुनन्दिनी श्रुति मे जाह्नवी पातु घ्राणयुग्मं सुरापगा रसनां पातु मे नित्यं गंगा पापप्रणाशिनी वदनं सकलं पातु सदा मन्दाकिनी मम स्कन्धौ पातु च मे बाहु गंगा सागरगामिनी करौ रक्षतु सा गंगा शम्भुमस्तकमण्डिनी हृदयं नाभिमध्यं च पातु देवनदी मम कटिद्वयं सदा पातु ब्रह्माण्डखण्डिनी मम जानुनी जह्नुजा पातु पायादोरुं त्रिमार्गगा गुल्फयुग्मं सदा पातु सा मे शर्मप्रदायिनी प्रपदं पातु मे नित्यं कलिकलमशनाशिनी काशीतलगताया च कालिन्दी संगमा च या सा पातु मम सर्वांगं गंगा गगनमेखला निर्जरैर्वन्दिताया च चतुर्वर्गफलप्रदा तस्या इदं च गंगायाः कवचं परमाद्भुतम् अनन्तव्याधिविध्वंसी कीर्तिबुद्धिप्रवर्धनं शोकदुःखप्रशमनं सर्वरक्षाकरं नृणां शत्रुर्विनाशनं शश्वत सुखसम्पत्प्रवर्धनं योधीयात् कवचं चेतन् मुक्तपापो भवेच्च सः एककालं द्विकालं च त्रिकालं च पठेत्तु यः
पठेद्यो वैशतावृत्त्या मासमेकं निरन्तरं धृत्वेदमकवचं कंठे गच्छेद्यो यत्र कुत्रचित् स्वप्ने मूर्तिमयीं गंगां वरदां सोऽपि पश्यति धनधान्यसमायुक्तः पुत्रपौत्रसमन्वितः त्रिषु लोकेषु पूज्यः शादस्य पाठान्न संशयः शृणुयात् परया भक्त्या वाच्यमानं नरोत्तमः सोऽप्यघोगविनिर्मुक्तो जीवन्मुक्तो भवेच्चयः दुर्भिक्षे दुर्गबन्धे विषमजलचये कानने दुष्टचौरे दीप्ते वहनि प्रदाहे प्रबलवरिपुभये राज्यदुःखे प्रवृत्ते स्मृत्वा देवीं च गंगां त्रिभुवनजननीं वा पठेद्यो हि चेतत् तैस्तैर्दुःखैर्विमुक्तो सपदि समनुजो जायते सत्यमेतत् कुलीनाय च दातव्यं गंगाभक्तिपराय च विष्णुभक्ताय शान्ताय श्रद्धानाय सर्वदा कुशिष्याय न दातव्यं दुष्टाय च विशेषतः दत्त्वा भक्ताय पुत्राय नेदं फलप्रदं भवेत् साधकाय च शान्ताय गुरोराज्ञानुवर्तिने दातव्यं च त्वया तात दत्त्वानन्तफलं भवेत्। श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीगंगाकवचं श्रीगंगादेव्यार्पणमस्तु। नारद उवाच ब्रह्मन् केन विधानेन सर्वपापक्षयो भवेत् कथं रक्षेत् सुरश्रेष्ठ साधकानां सुरापगा। ब्रह्मो उवाच साधु साधु त्वया पुत्र साधु कर्म प्रकाशितं कवचं जह्नुकन्याह्या त्रिषु लोकेषु दुर्लभम् अप्रकाश्यं च यद्गोप्य मतस्तत्त्ववदार्यताम्। विनियोगः ओम अस्य श्री गंगा कवच मंत्रस्य नारायण ऋषिर अनुष्टुप छंदः सर्वतीर्थोत्तमा गंगा देवता गंग बीजम गाह शक्ति अव्यक्तम कीलकम श्री गंगा प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शुभ्रां भोज शशि प्रभां शशिमुखीं स्वक्षाम्बुजाक्षीं परा मुक्ताहार लसत्कुचां मणिमये राभूषितां भूषणे कंचस्वर्णघटीवराभयकरां श्वेतांबराडंबरां पद्मोत्पीठगतां सुधासमुदितां श्रीदेवभूषां भजे। वंदे देवतरंगिणीं प्रतिदिनं ब्रह्माण्डमाखण्डिनीं शम्भोर्मस्तकमण्डिनीं मुररिपो रंघ्यम्बुजा सेविनीं कल्याणोत्सवकारिणीं कलिमलोन्मूलत्वनिर्मूलिनी मोक्षद्वारकपाटपाटनकरीं नित्यं चिदानन्दिनी। शिरो मे पातु सा गंगा दिव्याच्युतांघ्रुच्युता भालं भागीरथी पातु नेत्रे च जह्नुनन्दिनी श्रुति मे जाह्नवी पातु घ्राणयुग्मं सुरापगा रसनां पातु मे नित्यं गंगा पापप्रणाशिनी वदनं सकलं पातु सदा मंदाकिनी मम स्कंधौ पातु च मे बाहु गंगा सागरगामिनी करौ रक्षतु सा गंगा शंभुमस्तकमण्डिनी हृदयं नाभिमध्यं च पातु देवनदी मम कटिद्वयं सदा पातु ब्रह्माण्डखण्डिनी मम जानुनी जह्नुजा पातु पायादोरुं त्रिमार्गगा गुल्फयुग्मं सदा पातु सा मे शर्मप्रदायिनी प्रपदं पातु मे नित्यं कलिकलमशनाशिनी काशीतलगताया च कालिन्दी संगमाचया सा पातु मम सर्वांगं गंगा गगनमेखला निर्जरैर्वन्दिताया च चतुर्वर्गफलप्रदा
तस्या इदं च गङ्गायाः कवचं परमाद्भुतम् अनन्तव्याधिविध्वंसी कीर्तिबुद्धिप्रवर्धनं शोकदुःखप्रशमनं सर्वरक्षाकरं नृणां शत्रुर्विनाशनं शश्वत सुखसम्पत्प्रवर्धनं योधीयात् कवचं चेतन् मुक्तपापो भवेच्च सः एककालं द्विकालं च त्रिकालं च पठेत्तु यः पठेद्यो वैशतावृत्त्या मासमेकं निरन्तरं धृत्वेदमकवचं कण्ठे गच्छेद्यो यत्र कुत्रचित् स्वप्ने मूर्तिमयीं गङ्गां वरदां सोऽपि पश्यति धनधान्यसमायुक्तः पुत्रपौत्रसमन्वितः त्रिषु लोकेषु पूज्यः शादस्य पाठान्न संशयः शृणुयात् परया भक्त्या वाच्यमानं नरोत्तमः सोऽप्यघोगविनिर्मुक्तो जीवन्मुक्तो भवेच्चयः दुर्भिक्षे दुर्गबन्धे विषमजलचये कारणे दुष्टचौरे दीप्ते वहनि प्रदाहे प्रबलवरिपुभये राज्यदुःखे प्रवृत्ते स्मृत्वा देवीं च गङ्गां त्रिभुवनजननीं वा पठेद्यो हि चेतत् तैस्तैर्दुःखैर्विमुक्तो सपदि समनुजो जायते सत्यमेतत् कुलीनाय च दातव्यं गङ्गाभक्तिपराय च विष्णुभक्ताय शान्ताय श्रद्दधानाय सर्वदा कुशिष्याय न दातव्यं दुष्टाय च विशेषतः दत्त्वा भक्ताय पुत्राय नेदं फलप्रदं भवेत् साधकाय च शान्ताय गुरोराज्ञानुवर्तिने दातव्यं च त्वया तात दत्त्वानन्तफलं भवेत्। श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीगङ्गाकवचं श्रीगङ्गादेव्यार्पणमस्तु। नारद उवाच ब्रह्मन् केन विधानेन सर्वपापक्षयो भवेत् कथं रक्षेत् सुरश्रेष्ठ साधकानां सुरापगा। ब्रह्मो उवाच साधु साधु त्वया पुत्र साधु कर्म प्रकाशितं कवचं जह्नुकन्याह्या त्रिषु लोकेषु दुर्लभम् अप्रकाश्यं च यद्गोप्य मतस्तत्त्ववदार्यताम्। विनियोगः ॐ अस्य श्रीगङ्गाकवचमन्त्रस्य नारायण ऋषिरनुष्टुप् छन्दः सर्वतीर्थोत्तमा गङ्गादेवता गङ्गबीजं गाहशक्तिः अव्यक्तं कीलकं श्रीगङ्गाप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् शुभ्रां भोज शशिप्रभां शशिमुखीं स्वक्ष्याम्बुजाक्षीं परा मुक्ताहारलसत्कुचां मणिमये राभूषितां भूषणे कञ्चस्वर्णघटीवराभयकरां श्वेताम्बराडम्बरां पद्मोत्पीठगतां सुधासमुदितां श्रीदेवभूषां भजे। वन्दे देवतरङ्गिणीं प्रतिदिनं ब्रह्माण्डमाखण्डिनीं शम्भोर्मस्तकमण्डिनीं मुररिपो रङ्घ्यम्बुजासेविनीं कल्याणोत्सवकारिणीं कलिमलोन्मूलत्वनिर्मूलिनी मोक्षद्वारकपाटपाटनकरीं नित्यं चिदानन्दिनी। शिरो मे पातु सा गङ्गा दिव्याच्युताङ्घ्रुच्युता भालं भागीरथी पातु नेत्रे च जह्नुनन्दिनी श्रुति मे जाह्नवी पातु घ्राणयुग्मं सुरापगा रसनां पातु मे नित्यं गङ्गा पापप्रणाशिनी वदनं सकलं पातु सदा मन्दाकिनी मम स्कन्धौ पातु च मे बाहु गङ्गासागरगामिनी करौ रक्षतु सा गङ्गा शम्भुमस्तकमण्डिनी हृदयं नाभिमध्यं च पातु देवनदी मम कटिद्वयं सदा पातु ब्रह्माण्डखण्डिनी मम
जानुनी जह्नुजा पातु पायादोरुं त्रिमार्गगा गुल्फयुग्मं सदा पातु सा मे शर्मप्रदायिनी प्रपदं पातु मे नित्यं कलिकलमशनाशिनी काशीतलगताया च कालिन्दी संगमा च या सा पातु मम सर्वाङ्गं गंगा गगनमेखला निर्जरैर्वन्दिताया च चतुर्वर्गफलप्रदा तस्या इदं च गंगायाः कवचं परमाद्भुतम् अनन्तव्याधिविध्वंसी कीर्तिबुद्धिप्रवर्धनं शोकदुःखप्रशमनं सर्वरक्षाकरं नृणां शत्रुर्विनाशनं शश्वत सुखसम्पत्प्रवर्धनं योधीयात् कवचं चेतन् मुक्तपापो भवेच्च सः एककालं द्विकालं च त्रिकालं च पठेत्तु यः पठेद्यो वै शतावृत्त्या मासमेकं निरन्तरं धृत्वेदमकवचं कण्ठे गच्छेद्यो यत्र कुत्रचित् स्वप्ने मूर्तिमयीं गंगां वरदां सोऽपि पश्यति धनधान्यसमायुक्तः पुत्रपौत्रसमन्वितः त्रिषु लोकेषु पूज्यः स्यादस्य पाठान्न संशयः शृणुयात् परया भक्त्या वाच्यमानं नरोत्तमः सोऽप्यघोगविनिर्मुक्तो जीवन्मुक्तो भवेच्च यः दुर्भिक्षे दुर्गबन्धे विषमजलचये कानने दुष्टचौरे दीप्ते वहनि प्रदाहे प्रबलवरिपुभये राज्यदुःखे प्रवृत्ते स्मृत्वा देवीं च गंगां त्रिभुवनजननीं वा पठेद्यो हि चेतत् तैस्तैर्दुःखैर्विमुक्तो सपदि समनुजो जायते सत्यमेतत् कुलीनाय च दातव्यं गंगाभक्तिपराय च विष्णुभक्ताय शान्ताय श्रद्धानाय सर्वदा कुशिष्याय न दातव्यं दुष्टाय च विशेषतः दत्त्वा भक्ताय पुत्राय नेदं फलप्रदं भवेत् साधकाय च शान्ताय गुरोराज्ञानुवर्तिने दातव्यं च त्वया तात दत्त्वानन्तफलं भवेत्। श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीगंगाकवचं श्रीगंगादेव्यार्पणमस्तु।